अस्तु, तर्हि अद्यतनीयः कार्यक्रमः अत्र ईश्वरस्य आराधनं भवेत् आदौ इति धिया प्रथमतया अत्र विष्णोः एव भवेत् अभिवन्दनं, यतोहि साक्षात् एव स्मारितवती, कदाचित् विस्मरणं जातम् आसीत्। जय जय राम दयासुर सूदन, जय माधव जय विष्णु, जय लक्ष्मी मुख कमल मधोव्रत, जय दश कंधर जिष्णु, हर मम नर करिपो नारायण केशव कल्मख भारम, मामनुकंपय दीनमनाथं कुरु भवसागर पारम्, त्वं जननी जनकः प्रभुरच्युत, त्वं च सुहृत्कुलमित्रम्, त्वं शरणं शरणागत वत्सल, त्वं भवजलधिविहित्रम्, अपराधं मे मुरहर परिहर, कुर्वे चरणश्रयणम्, संसारार्णवतरणे करुणावरुणालय भवशरणम्, पुनरपि जननं पुनरपि मरणं, पुनरपि गर्भनिवासं, सोढुमहं प्रभुरस्मिन् माधव, मामुद्धर निज दासम्, पूर्वं सततमहं देहे कलयामीदमतत्त्वं, तदपि न मुञ्चति मामिह सम्प्रति पुत्रकलत्रममत्वम्, जय नारायण दुरित निवारण, अपनय भव भय मोहम, भक्त जन प्रिय पंकज लोचन, नारायण तव दासोऽहम्। अनेन सहैव अद्यतनीय कार्यक्रमस्य समारम्भः अत्र क्रियते। यथा वयं सर्वेत्र जानीमहे, अस्य कार्यक्रमस्य समारम्भः प्रथमतया वर्षत्रय पूर्वमेव जातम्। तत्र प्रामुख्येन चिन्तनम् एवम् आसीत् यत् संस्कृतक्षेत्रे ये केचन कार्याणि कुर्वन्ति, तदाधारीकृत्य एव अत्र तेषां कार्याणां समुपस्थापनं भवेत्। तत्रापि विशिष्य ये स्वतन्त्रतया कार्यं कुर्वन्ति, वेतनादिकं स्वीकृत्य कार्यं यदि करोति, तत्र वैशिष्ट्यं भवति, किन्तु भिन्नतया भवति। किन्तु अत्र स्वेच्छया ये कार्याणि कुर्वन्ति, तदाधारीकृत्य एव तेषाम् अत्र आह्वानं भवेत्। ते संस्कृतक्षेत्रे संस्कृतक्षेत्रीयाः भवन्ति अथवा संस्कृतेतर जनाः भवन्ति, तत्र भेदः नास्ति। केवलं संस्कृत क्षेत्रे कार्याणि यदि कुर्वन्ति, करिष्यन्ति वा इति अपि मनसि अपि अस्ति, तर्हि तेषाम् आह्वानं भवति। तत्र पदस्थाः भवन्तु पदस्थाः न भवन्तु, ये केचन भवन्ति तेषाम् अत्र आह्वानं भवति। अस्मिन् क्रमे एव भारतदेशात् नैके विद्वांसः विदुष्यः अत्र समागताः। एवमेव बहिस्थात् अपि केचन विद्वांसः अत्र समागतवन्तः। तेषाम् अत्र साक्षात्कारः जातः। तस्य साक्षात् तत्र स्थापनं वेबसैट् मध्ये वर्तते खलु। तस्मिन् क्रमे एव अद्यतनीया या वर्तते, तस्याः परिचयः पूर्वं CV रूपे तु उपस्थापितमेव, किन्तु यदा आचार्य सुमन महोदयः
लोयला कॉलेज लोयला महाविद्यालयस्य संस्कृतविभागाध्यक्षा भवन्ति, अस्मिन् मित्रमणयः भवन्ति। तेन तैः सह वार्ता जाता। स उक्तवान् यत् यदि उमा महोदय आगच्छति तर्हि वरं भविष्यति। तत्र किं वैशिष्ट्यं, किमर्थम् आह्वानं भवेत्, यत् भवान् इच्छति तत् तत्र प्राप्स्यति। तो तस्मिन् सन्दर्भे एव जातं यत् पारिवारिकी या स्थितिः आसीत्, सामाजिकी या स्थितिः आसीत्, तन्मध्ये सा संस्कृताध्ययनं कृतवती, समाजस्य कृते कार्याणि कृतवती। तत्सर्वम् एव श्रोतुम् अत्र वयम् अत्र स्मः। अनेन सहैव एतासां मनसि किं वर्तते, किं करणीयम् अग्रे, कानि कानि कार्याणि प्रचलन्ति, तत्सर्वम् अत्र समुपस्थापयिष्यन्ति इति एव धिया अत्र प्रथम प्रश्नरूपे, प्रथम जिज्ञासारूपे अत्र समुपस्थापनं करोमि। तो प्रायः प्रथमतया एव अहं स्वयमेव प्रश्न पृच्छां स्वीकृत्य अत्र अहम् उपस्थितः अस्मि। तो तत्र प्रथम प्रश्नरूपे वर्तते यत्र महोदया यथा इतिवृत्तमाध्यमेन सूचना प्राप्ता यत् विघ्नैः पुनः पुनः प्रतिहन्यमाना प्रारभ्य चोत्तमजनान् न परित्यजन्ति इति वयं नीति शास्त्रे वयं सर्वे जानीमः एव एतत् सन्दर्भे। तो तत्र एवं प्रतिहन्यमानापि भवति लक्ष्यसिद्धिमार्गात् कदाचित् न विचलिता जाता। तथा च स्वकीय जीवन यात्रा सौविध्यर्थम् अपि जनाः कार्याणि कुर्वन्ति। तत्र अध्ययन सन्दर्भे भवेत् अथवा पारिवारिक सन्दर्भे भवेत्, समाज सन्दर्भे भवेत्। तो एतेषाम् अन्वितिः कथं भवति अकादमिकीं यात्रां एवं प्रकारेण अद्यावधि चालयति, एतत् सन्दर्भे स्वकीयं अनुभवम् अत्र ख्यापयन्तु इति प्रथमा जिज्ञासा मम वर्तते खलु। महोदय, डॉक्टर उमा महेश्वरी महोदय, अनम्यूट करोतु कृपया। सर्वेभ्यः श्रीकृष्ण जन्माष्टमी शुभाशयाः। प्रथमतया अत्र ये संयोजकाः सन्ति, डॉक्टर विपिन महोदयः, डॉक्टर दीपिका दीक्षित भगिनी, अत्र उपस्थिताः पुष्पराज महोदय, ज्योत्स्ना भगिनी, शैलजा भगिनी, गौरी भगिनी, एतेषां सर्वेषां कृते मम हार्दिक नमस्काराः। तेन सह मम सुहृद् अस्ति, तथापि एक ज्येष्ठरूपेण अस्ति अत्र डॉक्टर सुमन महोदयः। तेषां द्वारा अत्र परिचिता अभवम् इत्यत्र एक आह्लादकर विषयः अस्ति। तेभ्यः मम धन्यवादान् समर्पयामि। इदानीं संस्कृतं तु बाल्यकालतः एव मम प्रियः विषयः आसीत्। विद्यालये मम पञ्चमकक्षायां केन्द्रीय विद्यालयः अस्ति, तत्र तु पञ्चमतः नवमपर्यन्तं संस्कृतम् अनिवार्यमेव आसीत्। तदा एक नूतन चतुर्थकक्षातः पञ्चमकक्षायाम् एक नूतन भाषा इति यदा भवति तदा ऑलरेडी अस्माकं गृहे केपि न जानन्ति, केपि अधिकपठितारः नास्ति, केपि न पाठयन्ति। भद्रं विद्यालयं प्रति नयन्ति, पुनः आनयन्ति, तावदेव अस्माकं पितृभ्यां शक्यते। एतत् संस्कृतं किञ्चित् अधिकम् अभवत् इति पश्यामः। लीला पार्थसारथी इति मम प्रथम संस्कृत अध्यापिका, तस्याः पाठनं बहु सरलम् आसीत्। हिंदी भाषायाः तु प्रथमकक्षातः एव परिचयः, तथापि पञ्चमकक्षायां प्राथमिक स्तरे सा यथा पाठितवती, संस्कृतं किमपि पूर्वमेव अहं जानामि इव
मम मनसि यथा विश्वासः भवेत् तथा पाठितवती। न केवलं तत्, यदा कदापि वयम् उत्तरं दद्मः तदा किमपि लेखनी वा अङ्कनी वा प्रतिवर्गे वयं पारितोषिकं प्राप्नुमः। अतः यदा यदा वर्गाः भवन्ति, संस्कृतवर्गः कदा आगच्छति इति अस्माकं एक विशेष प्रतीक्षा भवति। कारणं तादृशी अध्यापिका अस्ति। अध्यापकदिनावसरे मम प्रथम संस्कृत अध्यापिका स्मर्तुम् अत्र इच्छामि। तदनन्तरं पञ्चमकक्षातः नवमकक्षापर्यन्तम् अनिवार्यमेव। दशमकक्षायां तु आप्शनल् अस्ति। तदा केन्द्रीयविद्यालयस्य अरकोणं प्रिन्सिपल् आसीत् डॉक्टर CA शेषाद्रि महाभागाः। ते संस्कृत आचार्याः, किन्तु तस्मिन् समये ते प्रांशुपालः आसीत् विद्यालयस्य। केन्द्रीयविद्यालये तु प्रति गुरु बुधवासरे शनिवासरे च संस्कृत प्लेड्ज् भवति, संस्कृत प्रतिज्ञा भवति। कथञ्चित् लीलापारथसारथि महोदयायाः प्रोत्साहनेन तु प्रतिज्ञा तु कण्ठस्थम् अभवत्। तदा प्रांशुपालः यदा आसीत् सः संस्कृतज्ञः इति कारणेन तस्य स्वागतार्थं सर्वमपि प्रेयर् प्रार्थना अवसरे संस्कृतेन एव भवतु इति तत्रत्य आचार्याणां निर्णयः। तदा मम उच्चारणादिकं दृष्ट्वा प्रतिज्ञां यदा अहं स्वीकृतवती संस्कृतप्रतिज्ञां, तदा तस्य उच्चारणादिकं श्रुत्वा सः महोदय उक्तवान्, भवत्याः पिता किं करोति? पिता अत्रत्य कर्मकरः एव, अत्र प्यून् अस्ति पिता। अत्र विद्यालयस्य नैट् शिफ्ट् डे शिफ्ट् द्वयमपि पूर्ण सेक्यूरिटी कार्यं सः एव पश्यति। ग्रूप् डी सर्विस् अपि सः एव करोति। अस्माकम् अत्र सर्वेण्ट् क्वार्टर्स् अस्ति, वयम् अत्रैव वसामः इति सर्वं वयं परिचयं कृतवन्तः। तदा तस्य विशेष दृष्टिः मम उपरि आगतं। सः पृष्टवान्, भवती संस्कृतं पठति वा इति पृष्टवान्। अग्रे दशमकक्षायां संस्कृतं पठति वा इति। तर्हि संस्कृतं नास्ति किल विद्यालये इति, अहं पाठयामि चेत् पठति वा इति पृष्टवान्। प्रांशुपालः, विद्यालयस्य प्रांशुपालः पाठयति, तस्य अधीने वयं पठामः चेत् कीदृश एक गौरवास्पदम् अस्ति किल। अतः अस्तु अहं पठामि इति कृत्वा अङ्गीकृतवती। अस्माभिः सह 5 जनाः तस्य प्रेरणया आगताः, किन्तु 5 भाषाः 5 विषयाः सन्ति, तत्र संस्कृतम् अडिशनल् अस्ति। अतः केचन किं कृतवन्तः, गृहे भयं कारितवन्तः। पूर्वमेव बोर्ड् एग्जाम् अग्रे आगमिष्यति, दशमकक्षा नवमकक्षा अस्ति, पुनः दशमकक्षायां 6 विषयाः न भवन्तः किमर्थं स्वीकुर्वन्ति इति तत्र ममापि पितरौ उक्तवन्तः, अन्येषामपि उक्तवन्तः। तेषां मन्दं तेषां धैर्यस्खलनं जातम्। अवशिष्टा अहम् एका एव। अहं चिन्तितवती, अहमेका अस्मि, मां कुतः पाठयति? प्रांशुपालः अस्ति, किन्तु प्रांशुपालः पाठयितुं सिद्धः चेत् अहं 6 विषयान् स्वीकृत्य एव पठामि, चिन्ता नास्ति इति। प्रांशुपालः आगतवान्, सर्वे गताः। भवत्याः इच्छा अस्ति वा न वा? अहं पृष्टवती, भवतः पाठने इच्छा अस्ति वा न वा? भवान् पाठयामि इति उक्तवान्, भवान् पाठयति तर्हि अहम् अनुवर्तयामि, मम भयं नास्ति। भवन्तः यदा मम आचार्याः मया सह सन्ति तर्हि किमर्थं भीतिः? तत्सर्वं ते एव पश्यन्ति इति मम उत्तम एक विश्वासः। तद् उत्तरं सः भूयिष्टवान्। तदनन्तरं मम पूर्णदायित्वं सः एव स्वीकृतवान्। 9, 10, पुनः 11, 12 कक्षापर्यन्तम् अडिशनल् विषयरूपेण एव संस्कृतं स्वीकृत्य अध्ययनं कृतवती। अहम् एका एव छात्रा केन्द्रीयविद्यालयस्य। तदा बहु स्मरणानन्दकर विषयः अस्ति। एका प्रांशुपालस्य प्रकोष्ठे सः आचार्यः डॉक्टर CA शेषाद्रि महोदय, अहम् एका एव तस्य पुरतः भवामि, किन्तु 100 जनानां कृते पाठयति चेत् कीदृश गौरवेण पाठयति, तादृशं सः मत्वा पाठयति। सः कदापि वर्गसमये न उपविशति।
पुस्तकं न उद्घाटयति, सम्पूर्णं पुस्तकं तस्य कण्ठस्थम् आसीत्। पृष्ठम् उक्त्वा सः वदति स्म अस्मिन् पृष्ठे अस्ति इति। तदा तस्य अनुभव एतत् अपेक्षा अपि आसीत् तस्य अग्रिमवर्गे अहमपि तथा पुस्तकं अदृष्ट्वा तेन यद् पाठितं तत् अहं पठामि इति। तादृशं तेषां जीवनेन, तेषां जीवनस्य आचरणेन एव संस्कृत एकं तु संस्कृतं बहु सरलम् इति, अन्यत् एतादृश एक उत्तमपद्धत्यां भूत्वा, उन्नतपद्धत्यां भूत्वा एकस्याः छात्रायाः कृते तावत् अधः आगत्य बहुवारं यावत् अहं विस्मरामि, पुनः पुनः पाठयितुं पूर्णः एकः आचार्यः अस्ति चेत् तर्हि तस्य छात्रस्य भाग्यमेव। तादृश एक भाग्यं मम कृते प्राप्तं। तदनन्तरं भवती उक्तवती पद्धति संदर्भे, शिक्षण पद्धति संदर्भे वस्तुतः भिन्ना भिन्ना पद्धति भवति तत्र महाविद्यालयेषु विश्वविद्यालयेषु न केवलं विद्यालयेषु अपि तु विद्यालयस्थाः ये भवन्ति आचार्याः तन्मध्ये अपि शैली भिन्ना भिन्ना भवति। तो एकः छात्रः अस्ति, मन्ये आधुनिक छात्राः सन्ति, तेषां कृते अध्यापन शैली अथवा अध्यापन पद्धति कथं भवेत् एतस्मिन् सन्दर्भे भवती किं चिन्तयति? यतोहि छात्राः ये संस्कृत क्षेत्रतः आगच्छन्ति तेषां कृते समस्या नास्ति, ये नवीनरूपे ये आगच्छन्ति, ये कदाचिदपि अध्ययनं न कृतवन्तः ये, तेषां कृते अध्यापन पद्धतिः कीदृशी भवेत्? यदि उदाहरणमाध्यमेन यदि भवती कथयति तत् सर्वं वरं भविष्यति। तत्तु अहमेव प्रथम उदाहरणं, कारणं मम परिवारस्य बैकग्राउंड पश्यामः चेत् केपि पठितारः न सन्ति। यथा मम प्रथम अध्यापिका वस्तूनि आनीय वस्तूनां नामानि प्रदर्शयित्वा एवं कन्दुकं तत् कन्दुकम् इति सर्वं तादृशं पाठयन्ति। यदा वयं पुनः वदामः कन्दुकमेव ददाति अस्माकं समीपे, तादृश लघु लघु कन्दुकानि आनयति सा, यद् दातुं शक्नोति तादृश उदाहरणानि कृत्वा अस्माकं कृते पारितोषिकरूपेण दत्वा एकैक डेमोन्स्ट्रेशन्। प्रथमं हसन्मुखाः, छात्राणां समीपे अहं शिक्षकः भवान् छात्रः इति न, वयं मिलित्वा पठामः इति। सहना भवतु सहनौ भुनक्तु इति यः श्लोकः, यः मन्त्रः अस्ति, तस्य जीवनं मम अध्यापकाः कृतवन्तः। ते एव आदर्शरूपाः। समानं शेषाद्रि महोदय अपि आचार्यः इति एकः पदं रेस्पान्सिबल् पदम् अस्ति किल, तद् एकः छात्रः वा भवतु बहवः वा भवतु, अहम् अध्यापकः इति कृत्वा डौन् टु अर्त् क्षमया अवतरन्ति। अनन्तरं हसन्मुखाः, बहु बहु किं वदामः, कोपं विना। मम संस्कृत अध्यापकाः केऽपि कोपं न प्रकटितवन्तः। कोपं विना हसन्मुखाः छात्रा, यदि वयं दोषं कुर्मः इति चिन्तयन्तु, दोषस्य पुनः एवं दोषम् अस्ति इति न, ते सम्यक् उक्त्वा अस्माकं दोषम् अनुक्त्वा ते द्वित्रिवारं सम्यक् वदन्ति, तद् डेमोन्स्ट्रेशन् कुर्वन्ति। तत् दृष्ट्वा एव अस्माकम् एतत् दोषः अस्ति एवं न वक्तव्यम् इति वदति चेत् मनसि विश्वासः किञ्चित् चूर्णीभूतः भवति। तादृशं ते कृतवन्तः। एवमेव इदानीम् आधुनिकछात्राः वा भवतु, पुरातनछात्राः वा भवतु, आचार्यः छात्रः एकः एव। छात्रः आचार्यस्य सामीप्यम्, आचार्यस्य सङ्गः इच्छेत्, तादृशम् आचार्यः व्यवहरेत्। प्रथमम् एक कनेक्टिविटी आवश्यकम्, एक बन्धु, एक मैत्री आवश्यकं छात्र आचार्ययोः मध्ये। तत् वयं सम्पादयामः चेदेव वयं यत् वदामः तत् छात्रः श्रोतुं प्रेरितः भवति, श्रोतुम् उत्साहेन आगच्छति। कर्म श्रद्धया विद्यालयम् आगच्छति, उपविशति, श्रोतव्यमेव, मम अन्य कार्यं नास्ति, श्रोतव्यमेव, एतत् मम ललाटलिखितम् इति
छात्रः यदि चिन्तयेत् तथा आचार्यः न व्यवहरेत्। छात्रः आचार्यः कदा आगच्छेत् इति आकाङ्क्षया तिष्ठेत्, तादृशव्यवहारः अस्माभिः करणीयः। इदानीं मम कलाशालायां पश्यामः चेत् संस्कृत बैक्ग्रौण्ड्, संस्कृतं पूर्वं विद्यालये पठितवन्तः इति छात्राः न आगच्छन्ति। प्रथमतया संस्कृतम् इति एकः विषयः अस्ति इत्यपि ते न जानन्ति। अड्मिशन् सन्दर्भे वयं वदामः यथा तमिळ् भाषा अस्ति, यथा इंग्लिश् लिटरेचर् अस्ति, तादृश एक लिटरेचर् तमिळ् एतत् संस्कृतस्यापि अस्ति। यद् यद् भवन्तः अन्य विषयान् स्वीकृत्य भवन्तः करियर् रूपेण इच्छन्ति तत् सर्वं संस्कृतेन अपि साध्यं भवति इति सर्वम् उक्त्वा वयं तान् ते ग्राजुयेशन् किमर्थं सामान्य एक उद्योगार्थं गत्वा मम परिवारस्य पालनं करोमि इत्येव सामान्य गृहतः एव आल्मोस्ट् 80% जनानां पितरो पश्यामः चेत् कूलीजनाः एव। नित्य दैनन्दिन यत् मिलति तेन एव ते जीवनार्ह कार्यं कुर्वन्ति। तादृश बालकानां बृहत् स्वप्नादिकं नास्ति। एक ग्राजुयेशन् समापनीयम्, उद्योगार्थं गन्तव्यम्। तर्हि संस्कृतं स्वीकरोति चेत् तद् भवति एव इति अस्माभिः विश्वासः दातव्यः। अनन्तरं संस्कृतं यदा पठितुम् आगच्छन्ति, वयं अस्माकं सम्भाषणशिबिराणि यथा चालयामः, बहवः जानन्ति संस्कृतभारत्याः सम्भाषणशिबिरशैली बहु आकर्षकरं भवति। अतः प्रतिदिनं क्रीडा, प्रतिदिनं वस्तुप्रदर्शनं, संस्कृतेन सम्भाषणकल्पनम्, एवं सर्वं वयं क्रीडारूपेण एक किण्डर् गार्डन् रूपेण यदा कलाशालायां भवति तेषाम् एक यादृश वातावरणं गृहे न पश्यन्ति तादृश वातावरणं कलाशालायां संस्कृतभाषायां पश्यन्ति। अन्य विषयेषु तादृशं न भवति, सीरियस् एव पाठनं चलति। किन्तु अस्माकं तु किण्डर् गार्डन् एव किल, यद् अन्यत्र न भवति। प्रारम्भतः सम्प्रति महाविद्यालये अपि भवती पाठनं करोति, तो किण्डर् गार्डन् भवती कृतवती। प्रारम्भिक स्तरेषु तत् सर्वं सम्यक् अस्ति, किन्तु यदा उच्च स्तरेषु उच्चशिक्षायां वयम् आगच्छामः तत्र ग्रन्थादीनाम् अध्यापनं यत् भवति तत् पूर्णतया भिन्नं भवति। तत्र यदा सत्रसन्दर्भे यदि पश्यामः चेत् तत्र इतोपि भिन्नता समागच्छति। केन प्रकारेण पाठ्यक्रमस्य पूर्णता भवेत्, सम्पूर्तिः भवेत्, यतोहि बाध्यकारी भवति, एवं प्रकारेण। तो तत्र अध्यापनशैली कथित भिन्ना भवितुमर्हति। तत्र केन प्रकारेण भवेत्। अस्तु, एतत् बहु विस्तृता चर्चा अस्ति, अन्यापि सन्ति। एतस्य मात्रम् अहम् उत्तरं दास्यामि। यदि वयं किण्डर् गार्डन् इति आरम्भस्तरे कुर्मः, तथापि दीर्घ गभीर विषयमपि वयं बहु मैत्रीरूपेण पाठयितुं शक्नुमः। श्लोकानां कण्ठस्थं कारयितुम्, एक क्रीडारूपेण कारयितुं शक्नुमः। सर्वदा अस्माभिः गभीरविषयाः गभीरतया एव दातव्यम् इति नास्ति। छात्राः उत्साहेन न उपविशन्ति तर्हि कीदृश गभीरता भूत्वा किं प्रयोजनम्। सिलेबस् निश्चयेन वयं समापयितुं शक्नुमः यदा छात्राः उत्साहेन पठन्ति, तेषाम् एक लयः स्यात् वर्गे। तादृश वयं पाठ्योपकरणानां कुमारसम्भवं वा भवतु, मेघसन्देशं वा भवतु, कथारूपेण एनाक्ट् कृत्वा वयं तत्र किम् आक्टिङ्ग् इत्यादिकं कृत्वा तादृश श्लोकमेव एक सम्भाषणप्रदर्शनरूपेण कृत्वा दर्शयित्वा सन्दर्भस्य मानसिकस्थितौ सन्दर्भस्य उपस्थापनं कृत्वा तदनन्तरं श्लोकस्य पाठनं कुर्मः, बहु शीघ्रम् अवगच्छन्ति। श्लोकमपि ते बहु सरलतया ते कण्ठस्थं कुर्वन्ति। निश्चयेन भवती सम्यक् रूपेण उक्तवती। अस्तु, धन्यवादाः। अन्येपि अत्र प्रश्नाः सन्ति। धन्यवादः महोदय। धन्यवादः। प्रणमामि महोदय। नमस्कारः। मदीया जिज्ञासा एवम् अस्ति महोदय, अस्माकं संस्कृतौ गुरोः स्थानं महनीयं भवति। भवतीनां जीवने अपि गुरोः स्थानं तादृशेव इति अनुमीये।
एतद् विषये संक्षिप्त स्वाभिमतम् अत्र प्रस्तुवन्तु कृपया। संस्कृतं सामान्यतया एव स्वाभाविकतया एव गुरुस्थानं भवति। भारतवर्षं सर्वसमर्थं जगद्गुरुं करवाम इति उक्तवन्तः। कारणं सामर्थ्यम् अस्ति, प्रकृत्या एव सामर्थ्यम् अस्ति। यदा एक पुष्पं विकसति, भ्रमराः आगच्छन्तु इति पुष्पेण आह्वातव्यं नास्ति किल। पुष्पम् अस्ति, पुष्पं विकसति, भ्रमराः आगच्छन्ति। एवं संस्कृते विद्यमान एक किं वदामः, अस्माकं वाङ्मयमेव आकर्षणं करोति। वेदवाङ्मयतः आरभ्य आधुनिकमपि भवतु, सर्वमपि सांस्कृतिकयुक्तं भवति। इदानीं मम अध्यापकः, विद्यालयस्य अध्यापकः सामान्यं वदति, इदानीम् उत्तमजनः अधमजनः कः भेदः, अहं कस्मिन् लैन् मध्ये अस्मि, अहम् अधमः वा उत्तमः वा, कथम् अहं पश्यामि माम् इति। एकमेव, मनस्येकं वचस्येकं कर्मण्येकं महात्मना। मनसि अन्यत्, वचसि अन्यत्, कर्मण्यन्यत्, दुरात्मना। बहु सरलं किल। अत्र पाण्डित्यं न आवश्यकम्। अस्माकं एक किं वदामः, लैन् द्वयमेव अस्ति। एतद् एकस्मिन् श्लोके भवान् कः कस्मिन् पक्षे अस्ति इति भवान् स्वयं यथा अवगच्छेत्, तादृशश्लोकः सरलतमः श्लोकः अस्ति। सरल श्लोक एवं बहुविधम् अस्ति किल अस्माकं वाङ्मये। यत्किमपि स्वीकरोतु। एवम् अन्यदेकम् अस्ति, किं यागेन यथा कनकं चतुर्विधं परीक्ष्यते निघर्षणच्छेदेन तापताडनैः, तथा चतुर्विधं मनुष्यः परीक्ष्यते त्यागेन, शीलेन, गुणेन, कर्मणा। त्यागः आवश्यकः, शीलः आवश्यकः, गुणः आवश्यकः, अनन्तरम् एतत् सर्वं कर्मणि भवेत्। एवम् एक आत्मसन्दर्शनं कृत्वा आत्मसंस्कारं कर्तुम् अस्माकं कृते यथेष्ट सरलश्लोकाः सन्ति। अनन्तरं मम जीवने संस्कृत अध्यापकम् अहं न दृष्टवती एव। यत् ते उक्तवन्तः, यत्किमपि ते श्लोकं पाठितवन्तः, ते जीवने आचरितवन्तः। आचार्याः आसन्। अतः एव वयं सर्वदा तद् किमर्थम् इत्युक्ते ते बहु शीघ्रं कनेक्ट् कुर्वन्ति। अस्माकं प्रार्थना एव अस्ति, सहना भवतु सहनौ भुनक्तु इति एकः सङ्कल्पः एव किल। छात्रः आचार्यः स्वयं मिलित्वा तेषाम् उद्धरणं भवतु इत्येव प्रथमसङ्कल्पः। तादृशसङ्कल्पः कस्यापि विषये आरम्भं कुर्मः वा, वयं प्रार्थनया एव आरम्भं कुर्मः। संस्कृत सङ्कल्पेन एवं कुर्मः। मनसि यद् वयं भावयामः तदेव वयं भवामः, यद्भावं तद्भवति। सङ्कल्पः एव मिलित्वा चलामः चेत् छात्रः स्वयम् आगच्छति एव, प्रकृत्या आगच्छति। तत्र क्लेशः, मनसि वयं तद् अनुभूय वयं कुर्मः चेत् पर्याप्तं भवति। महोदय, भवती सम्यक्तया यथा तत् तेन उक्तवती, अत एव अस्तु महोदय, मुहुर्मुहुः धन्यवादः। धन्यवादः। सर्वेभ्यः नमांसि। नमस्कारः। मम प्रश्नः अस्ति, एनसीसी योजनायाः अन्तर्गतं सहायक सम्पादिकारूपेण कार्यं कुर्वन् भवत्याः अनुभवः कः आसीत् इति? तत्तु संस्कृत एक विश्वरूपदर्शनं दृष्टमिव आसीत्। एनसीसी न्यू कैटलॉगरम् इति एकम् अस्ति, विश्वे एकत्र एव अस्ति, अस्माकं मद्रास् यूनिवर्सिटी मध्ये अस्ति। तस्य अध्यक्षः आसीत् अस्माकं डॉक्टर सिनिरुद्ध दास महोदयः। तेषां आरम्भकालतः श्री डॉक्टर राघवन महोदय कालतः एव अस्ति तत्, किन्तु अत्यधिकं तद् प्रधानभूतेन डॉक्टर सिनिरुद्ध महोदय एव तस्य तस्य अध्यक्ष पदं यदा आसीत् तस्मिन् समये बहु अधिकं तत्र अवधारणं कृत्वा सः कृतवान् अस्ति।
प्रथमतया न्यू कैटलॉगरम् इत्युक्ते किम् अस्ति इत्युक्ते यत्र यत्र ताडपत्रग्रन्थाः अन्य किमपि मैन्युस्क्रिप्ट्स् सन्ति तत्र विश्वे तादृश एक मैन्युस्क्रिप्ट् लैब्ररीस् सन्ति किल तत्र डिस्क्रिप्टिव् कैटलॉग इति भवति तेषां सविधे कीदृश मैन्युस्क्रिप्ट् अस्ति कस्मिन् स्थितौ अस्ति के विषयाः सन्ति लेखकः कः तत्र एट्रिब्यूशन् वा अथवा एतद् बहु कन्फर्म्ड् लेखकः इति किमपि अस्ति कोलोफोन् इति उच्यते तत्र विवरणं दत्तं भवति तादृश डिस्क्रिप्टिव् कैटलॉग सर्वं संकलय्य न्यू कैटलॉगरं मध्ये सर्वेषां विवरणानि एकत्र एव यथा भवेत् तादृश एक रेफरेन्स् पुस्तकम् अस्ति न्यू कैटलॉगरं द्वारा इदानीम् एक ब्रह्मसूत्र अस्ति तत्र कतिविध भाष्यानि सन्ति वयं संस्कृत लिटरेचर मध्ये भाष्यानि श्रुतवन्तः किन्तु आहत्य पब्लिश्ड् अनपब्लिश्ड् सर्वस्य विवरणं तद् कुत्र लभते कस्मिन् स्थितौ अस्ति कस्यां लिप्याम् अस्ति इति सर्वविध विषयः यत् अस्ति तस्य डिस्क्रिप्टिव् कैटलॉग अस्ति तस्य डिस्क्रिप्टिव् कैटलॉग नंबर तत्र यच्छन्ति रेफरेन्स् यच्छन्ति इदानीं एतत् आधुनिक शोधछात्रः कोऽपि अनपब्लिश्ड् मैन्युस्क्रिप्ट् कर्तुम् इच्छति इत्युक्ते न्यू कैटलॉगरम् आल्मोस्ट् 42 वॉल्यूम्स् अस्ति अतः पर्यन्तम् तत्र गत्वा वयं लेखकं जानीमः चेत् लेखकस्य नाम्ना अथवा कार्यमेव जानीमः चेत् कार्यस्य नाम्ना वयं पश्यामः चेत् तत्र कुत्र कुत्र लभते इति विवरणं वयं प्राप्तुं शक्नुमः तदनन्तरं वयं तस्य रेफरेन्स् उपयुज्य तत् पाण्डुलिपि पुस्तकालयं प्रति वयं सम्पर्कं कुर्मः चेत् तेषां पुस्तकालये यथा प्रोटोकाल् अस्ति तदनुगुणं ते दातुं शक्नुवन्ति इदानीं चेन्नै नगरे पश्यामः चेत् गवर्नमेंट ओरिएंटल मैन्युस्क्रिप्ट लाइब्रेरी इति एकम् अस्ति अनन्तरं थियोसॉफिकल सोसाइटी द्वारा चाल्यते अडियार लाइब्रेरी इति एकम् अस्ति अस्माकं हस्ते तु एतत् द्वयम् अस्ति ततोपि न्यू कैटलॉगरं मध्ये संपूर्ण आभारते यद् विद्यमानम् अस्ति कदाचित् विदेशस्य किमपि मिलति चेदपि तस्य विवरणम् अत्र दीयते इदानीं वयम् एक एडिशन् कर्तुम् इच्छामः चेत् पब्लिश्ड् वा अनपब्लिश्ड् वा इति तत्र दृष्ट्वा तदनन्तरं तस्य उपलब्धिः इदानीं कैटलॉगरं बहु पूर्वं कृतवन्तः स्युः इदानीं तस्य उपलब्धिः अस्ति वा न वा इति वयं पुस्तकालय ग्रन्थालयं गच्छामः चेत् तस्य उपलब्धिः अस्ति चेत् GOML उच्यते गवर्नमेंट ओरिएंटल मैन्युस्क्रिप्ट लाइब्रेरी तत् वयं स्नाप् स्वीकर्तुं शक्नुमः तदनन्तरं वयम् एडिशन् कर्तुं शक्नुमः तद् ग्रन्थलिप्यां स्यात् तेलुगु लिप्यां स्यात् किन्तु संस्कृत काव्यानि इदानीम् अहम् एक एडिशन् कृतवती यङ्लुक् कारिका संग्रहः इति एक कार्यम् अस्ति अनन्तरं नानार्थ शब्दरत्नम् इति एकम् आसीत् तस्य लिपि तस्य इंग्लिश कैलिग्राफी लिप्या रोमन स्क्रिप्ट मध्ये अडियार लाइब्रेरी मध्ये प्राप्तं समान कार्यं गवर्नमेंट ओरिएंटल मैन्युस्क्रिप्ट लाइब्रेरी मध्ये तेलुगु लिप्यां प्राप्नुमः तत् सर्वं स्वीकृत्य वयं एडिशन् यथा कुर्मः तद् मैन्युस्क्रिप्टोलॉजी अनुगुणं कथं वयं एडिटिंग कुर्मः तादृशं वयं एडिटिंग कर्तुं शक्नुमः तस्य एक प्रैक्टिकल ज्ञानं एनसीसी द्वारा एव प्राप्तम् एनसीसी मध्ये एव वयं किमपि धैर्येण मिलति वा न एवम् अस्ति वा न वा न केवलं तत् केवलं भारत विद्यमान संस्कृत साहित्ये केवलम् एक आवलिः कः ग्रन्थः कः लिखितवान् कुत्र लभते इति प्रश्नस्य आवली मात्रं 42 वॉल्यूम्स गच्छति चेत् अस्माकं संस्कृत वाङ्मयस्य एक विस्तारं पश्यामः
तद् बहु गौरवास्पदं भवति। तादृश कस्यापि भाषायाः अस्ति वा प्रथमं मैनुस्क्रिप्ट् लैब्ररी मध्ये यद्यद् अस्ति केवलं रेफरेन्स् मैनुस्क्रिप्ट् आवली मात्रं 42 वाल्यूम्स्, आवली विवरणं न, आवली मात्रं, तत्रापि विवरणम् अधिकं नास्ति, केवलं रेफरेन्स् नम्बर् एव दीयते। तत् एकस्य वाल्यूम् कृते 200 पेजेस् मिनिमम् भवति। तादृशं 42 वाल्यूम्स् अस्ति इत्युक्ते चिन्तयन्तु अस्माकं संस्कृतज्ञानपरम्परायाः विश्वरूपं कथं भवति। तद् तत्र कार्यं कृतवती इति चेत् विश्वरूपदर्शनमेव अभवत् इव अस्ति। यदा कदापि अहं कुत्रापि एडिटिङ्ग् कार्यं कर्तुम् इच्छामि, NCC एव करोमि। तदर्थं मम आचार्याः सन्ति, डॉक्टर सिनिरुद्ध दास्, डॉक्टर ममता दास्, एते एव पितृसमानाः। मम मार्गदर्शनं ते एव कुर्वन्तः सन्ति इदानीमपि। ரொம்ப நன்றி மேடம். Thank you. धन्यवादः। एवं ये संस्कृतस्य उपरि शोधनं कर्तुम् इच्छन्ति तत्र रेफरेन्स् कुर्वन्ति चेत् किञ्चित् एक सर्वे मध्ये तत् प्रधानभूतं भवेत्। NCC ऑनलाइन में अवेलेबल, वन्दे मातरम्, वन्दे ट्रस्ट, वन्दे मातरम् लाइब्रेरी ट्रस्ट, यस, तत्र ऑनलाइन मध्ये एव वयं NCC डिजिटल स्कैन्ड कॉपी मिलति, सर्वैः द्रष्टुं शक्यते। नमो नमो महोदय। नमस्कारः भगिनी। महोदय, एक प्रश्न अस्ति। टोलकाप्रियम् इत्यस्य अनुवादः संस्कृत समाजहिताय एव इति तस्मिन् सन्दर्भे भवत्याः कः अभिप्रायः? टोलकाप्रियम् इत्यस्य अनुवादः संस्कृत समाजहिताय एव इति एतस्मिन् सन्दर्भे भवत्याः कः अभिप्रायः? अहं प्रश्नं न अवगतवती। संस्कृत एषा पृच्छति टोलकाप्रियम् इत्यस्य अनुवादः भवत्या क्रियते, तस्य उपादेयता संस्कृतसमाजाय किम् अस्ति, समाजनिमित्तं किम् अस्ति, एतत् सन्दर्भे स्वाभिमतं सिद्धस्ति। तत् सन्दर्भे प्रश्नः अस्ति। इदानीं भारतीय परम्परा इति पश्यामः, संस्कृतिः इति पश्यामः चेत् आदिम भाषाः इति पश्यामः चेत् तत्र संस्कृतं तमिळ् इति द्वयम् इति इदानीं सर्वैः यथा स्वीकृतिः अस्ति तादृश एक चिन्तनम् अस्ति। इदानीं तमिळ्नाडु राज्ये अहम् अस्मि इति कारणेन अत्र पूर्वजाः यानः वयं पश्यामः, तमिळ् ये जानन्ति ते संस्कृतमपि जानन्ति स्म। संस्कृतं ये जानन्ति ते तमिळ् साहित्यमपि पठन्ति स्म। इदानीं किञ्चित् काल अनन्तरं किं भवति, संस्कृतम् एकमेव, अन्यभाषा एव मास्तु इति इदानीं महोदय पृष्टवान्, आधुनिकछात्राणां विषये किं वदति इति। आधुनिकछात्राणां विषये किमपि वक्तव्यं चेत् किमर्थं वयं होलिस्टिक् इति वदामः किल, सर्वं स्वीकर्तुं, सर्वम् अङ्गीकर्तुं, सर्वम् एकवारं द्रष्टुं वित् ओपन् मैण्डेड् वयं पश्यामः चेत् अस्माकं वयं जिज्ञासवः चेत् तादृश भवामः। यदा वयं जिज्ञासवः स्मः, एकस्मिन्नेव मार्गे गच्छामि चेत् तद् ज्ञानपरम्परा न भवति। पूर्वतन ऋषयः ते केवलं संस्कृतेन दत्तवन्तः इति न अस्ति किल, तेषां या भाषा अस्ति, ज्ञानं तु एकमेव। ते यदा प्रतिपादितवन्तः एकभाषया प्रतिपादितवन्तः। तादृशं पूर्वजाः ऋषयः संस्कृते यथा दत्तवन्तः, तमिळ् भाषायामपि तथा दत्तवन्तः। न केवलं तत्, केचन ऋषयः सन्ति, अगस्त्य मुनिः श्रुतवन्तः स्युः। अगस्त्य मुनिः पश्यामः चेत् तमिळ् साहित्ये अपि अगस्त्य मुनेः रेफरेन्स् अस्ति। एतद् संस्कृत साहित्ये अपि वयं पश्यामः, आयुर्वेद ग्रन्थादिकं पश्यामः चेत् अगस्त्य मुनिः समानम् अत्रापि। एवमेव व्याकरणं पश्यामः चेदपि मुनेः रेफरेन्स् अस्ति। अत्र
तमिळ् भाषायां तोल्काप्पियम् इति यद् अस्ति, पूर्वम् एक व्याकरण परम्परा आसीत्, तस्य एक समरैस्ड् वर्षन् एव तोल्काप्पियम् अस्ति। तर्हि तस्य पूर्वतन व्याकरण परम्परा का इत्युक्ते अगस्त्यमुनेः व्याकरण परम्परा। सो अगस्त्यमुनेः व्याकरण परम्परा चेत् संस्कृतं तमिळ् उभयोः अपि व्याकरण एक भाषा एव आसीत् किल तदा। संस्कृतस्य यत् इदानीमेव वयं किं सेग्मेंट कुर्मः, पूर्वं तथा न आसीत्। इदानीं लिंग्विस्टिक्स् इति किमर्थम् अस्ति, लैंग्वेज साइंस, मनुष्यस्य भाषायाः अवगमनं कथं कुर्मः इति तस्य अवगमनार्थं कारक ज्ञानम् अस्माकं यथा तस्य कान्सेप्ट् यथा इदानीम् अस्माकं प्रयोगकरम् अस्ति। संस्कृत भाषायाः एव कारकं वयम् अवगच्छामः वा, संस्कृतभाषायाः मात्रं वयं विभक्तेः ज्ञानं प्राप्नुमः वा न। पाणिने यद् वयं पठामः कारकम्, अस्माकं व्याकरणकारकं सम्पूर्ण मानव भाषाणां स्टडी अस्माभिः कर्तुं शक्नुमः। एक स्ट्राटेजी वयं ततः किं वदामः, युक्तिं ततः वयं प्राप्नुमः। तादृश परम्परा, तादृश ज्ञानकोशः अस्माकं सविधे अस्ति। एवं तमिळ् भाषायामपि अस्ति। संस्कृतस्य बहूनि पदानि तादृश व्याकरणग्रन्थेषु साम्यता दृश्यते। कारतन्त्र व्याकरणस्य तोल्काप्पियं व्याकरणस्य साम्यता, पद साम्यता दृश्यते। कारकपटलम् इति तमिळ् भाषायाः व्याकरणम् अस्ति। तमिळ् भाषायाः व्याकरणग्रन्थः कारकपटलं, शीर्षकं पश्यतु, संस्कृतनाम अस्ति। अतः एवम् अस्माभिः तमिळेव संस्कृतं मास्तु इति केचन चिन्तयन्ति, केचन युवः चिन्तयन्ति। संस्कृतमेव तमिळ् मास्तु इति केचन चिन्तयन्ति। एवं न भवेत्। वयं जिज्ञासवः स्मः। वयं यदा अध्येतारः स्मः, ज्ञानम् एकं, या कापि भाषा भवतु, कथं ते उक्तवन्तः, इतः कथम् उक्तवन्तः, अस्य कथम् उक्तवन्तः। इदानीं दण्डी अलङ्कारः इति वयं जानीमः। दण्डी अलङ्कारम् इति तमिळ् भाषायाम् अस्ति। दण्डी अलङ्कारम् इति नाम। पिङ्गल निघण्टु, पिङ्गलाचार्यस्य निघण्टु संस्कृतार्थं पृथक् अस्ति। पिङ्गल निघण्टु इति समान नाम तमिळ् भाषायाः कृते अपि अस्ति। एवम् अस्ति चेत् वयं कथं तमिळ् भाषायाः त्यागं कुर्मः। वास्तविकतया अहं तमिळ् न पठितवती, विद्यालये अहं तमिळ् न पठितवती। यदा संस्कृतं पठितवती, संस्कृतस्य परम्पराण तद् ज्ञान वाङ्मयस्य नामानि तमिळ् भाषायाः कृते अपि तथैव दत्त्वा तमिळ् भाषायाः कृते विवरणं कृतवन्तः। इत्युक्ते संस्कृतम् एक मॉडल आसीत्। एक भाषाशास्त्रं निर्मातुं संस्कृत भाषाशास्त्रम् एक मॉडल आसीत्। तमिळ् भाषायाः भाषाशास्त्रं कर्तुं का भाषा प्राचीना इति यत्र अहं न वदामि, तत्र इतोपि संशयः अधिकः अस्ति। किन्तु मॉडल इति यदा वयं पश्यामः, अस्माकं वेदांग मॉडल सर्वम् उपयुज्य एव अन्य सर्वं मौखिकमेव आसीत्। किन्तु यदा वयं लेखन एतत् ज्ञानस्य लिखितरूपेण स्थापनीयम्, एक शास्त्ररूपेण इति स्थापयामः चेत् संस्कृतं तत्र अग्रे तिष्ठति। संस्कृतस्य मॉडल रूपेण मॉडल स्वीकृत्य एव इदानीं कंप्यूटर लैंग्वेज, सॉफ्टवेयर लैंग्वेज क्रिएट कर्तुं पाणिनेः व्याकरणम् उपयोगः यथा अस्ति, तद् मॉडल एव किल, आदर्शमस्ति। किन्तु संस्कृत भाषा भवति वा कंप्यूटर लैंग्वेज कृते? आङ्ग्लभाषा एव। आङ्ग्लभाषा अपि नास्ति, तद् एक मेटा लैंग्वेज एकम् अस्ति। तादृशमेव वयम् अवगन्तुं शक्नुमः। किन्तु संस्कृतम् अवगच्छामः चेत् तमिळ् अपि अवगन्तव्यं। तर्हि तमिळ् जनाः संस्कृतस्य वाङ्मयस्य अवगमनं यथा कुर्युः, तादृश एक सङ्कल्पः करणीयः इति मत्वा एव तमिळ् जनानां सारल्यार्थं ये ज्ञानं ज्ञातुम् इच्छन्ति, तेषां कृते हिन्दी न अवगच्छन्ति, इंग्लिश न अवगच्छन्ति, ते तु पूर्णं तमिळ् माध्यमेन एव पठन्ति। यथा जापनीस् जनाः जापनीस् लैंग्वेज अन्ये तद् ट्रान्स्लेट् कृत्वा यच्छन्तु, वयं तु जापनीस् लैंग्वेज मध्ये एव पठामः इति सङ्कल्पेन सन्ति। तादृशमेव तमिळ् जनाः अपि अत्र सन्ति।
तर्हि संस्कृतस्य अवगमनं तस्य वाङ्मयस्य दृष्टिकोणम् अस्माभिः दातव्यम् इत्युक्ते तमिळ् भाषया अपि दातव्यम्। पूर्वं दत्तवन्तः, इदानीम् आधुनिककाले किञ्चित् स्थगितम् अस्ति। अतः आधुनिककाले पाण्डित्य तमिळ् विहाय इदानीं यथा छात्राः युवाः अवगन्तुं शक्नुवन्ति तादृश सरल तमिळ् भाषया प्रक्रिया दृष्ट्या अहं संस्कृत व्याकरणं लघुसिद्धान्तकौमुदी पुनः तोल्काप्यं कातन्त्रस्य साम्यम् अस्ति इति ज्ञापयितुं कातन्त्रव्याकरणस्य एतद् तमिळ् अनुवादं कुर्वती अस्मि। एवमेव तमिळ् साहित्यस्य अपि अवगमनम् अस्माभिः करणीयमस्ति। संस्कृतजनैः अपि तमिळ् साहित्यं वयं निराकर्तुं न शक्नुमः। तमिळ् साहित्यस्य मूल्यं ज्ञातव्यं चेत् तमिळ् साहित्यं तमिळ् वाङ्मयस्य अपि संस्कृतीकरणं करणीयम् अस्ति। तद् विचिन्त्य एव एस्.एन्. श्रीरामदेशिकन् एते सर्वे किं कृतवन्तः, आतिचूडी, औवैयार् तेषां भारतीयार् कविताः सर्वमपि संस्कृतेन अनुवादं कृतवन्तः सन्ति। तादृशे तत्सर्वं दृष्ट्वा एव अहं किमपि नूतनतया न करोमि। यद् अस्माकं पूर्वजाः कृतवन्तः तया पद्धत्या एव अहमपि किमपि अस्माकं जीवनकाले किमपि वा लघुकार्यं तमिळ् संस्कृतम् उभयोः यथा ब्रिड्जिङ्ग् भवेत् तादृशं करोमि इति चिन्तनम्। धन्यवाद महोदय। नमो नमः महोदय। नमो नमः। ममापि एकः प्रश्नः अस्ति अत्र। द्विचक्रिकाभियाने चेन्नईतः पोण्डिचेरी पर्यन्तं गमने कीदृशः अनुभवः प्राप्तः? तदा अहं यस्यां कलाशालायाम् इदानीं HOD रूपेण अस्मि तस्यां कलाशालायां BA संस्कृतं प्रथमवर्षं पठन्ती अस्मि। तदा NCC इति एकम् आसीत्। एतत् NCC भिन्नं, न्यू कैडेट् कॉर्प्स् इति, तद् NCC भिन्नम्। एतत् NCC ट्रेनिंग सन्दर्भे अस्माकं कृते साइकिल एक्स्पेडिशन कृतवन्तः। तदा मम पितुः समीपे साइकिल इत्यादिकं न आसीत्। वयम् एक हायर साइकिल दिनद्वयस्य कृते बुकिंग कृत्वा तद् स्वीकृत्य चेन्नई मैलापुरतः प्रारभ्य सेव ऑयल इति आसीत्। इत्युक्ते पेट्रोल डीजल इत्यादिकम् अधिक व्ययम् अनावश्यकतया न कुर्मः। अधिकं वयं पोल्यूशन निमित्तम् अस्माकं योगदानं न स्यात्। यावत् वयं सरलतया गच्छामः साइकिल यानेन गच्छामः चेत् किञ्चित् वा पर्यावरणस्य संरक्षणं भवति इति सर्वं प्लकार्ड् सर्वं दत्वा तत्र कल्पाकं पर्यन्तम् एकं दिनं, पुनः द्वितीयं दिनं कल्पाकं पूर्णम् आसीत्। प्रातः आरभ्य कल्पाकं पर्यन्तं गन्तुं सायं रात्रि अभवत् तत्र वासः। अनन्तरं तत्र अहम् एका न गतवती, 200 चेन्नई नगरस्य कैडेट् सर्वे तत्र भागं गृहीतवन्तः। तत्र बहु युवावस्था किल, शीघ्रं कः अहमहमिकया कथं गच्छामः इति कृत्वा कल्पाकं पर्यन्तं गतवती वा इति एव चिन्तनं। पुनः द्वितीयं दिनं पश्यामः चेत् पाण्डिचेरी गतवन्तः। पुनः पाण्डिचेरी मध्ये एकं दिनं वासः। साइकिल यानेन एव पाण्डिचेरी आश्रमादिकं तत्रत्य समुद्रतीरादिकं भ्रमणं दर्शनं, पुनः ततः पुनः कल्पाकं प्रत्यागमनं, कल्पाकंतः पुनः चेन्नई प्रत्यागमनं। प्रत्यागमन सन्दर्भे कलाशालायां प्रथमा का प्रविशति इति एव मम कलाशाला अहमेव प्रथमा प्रविशामि इति कृत्वा ततः तद् रेस् इत्यादिकं कृत्वा आगमनं। तद् किमर्थं तद् साइकिल एक्स्पेडिशन तदा एक उत्साहकरम् आसीत्। किन्तु तत् एक कार्यं यत् विद्यालये दत्तवन्तः, इदानीमपि अस्मिन् वयसि अपि किमपि नास्ति चेत् साइकिल स्वीकृत्य गच्छामः इति आसीत्। शिबिर चालनम् आसीत्। अहं विद्यार्थी विस्तारिका आसम्, संस्कृतभारत्याः विद्यार्थी विस्तारिका आसम् पठनकाले। तदा
अत्र शिबिरम् आवश्यकं तत्र शिबिरम् आवश्यकम् इत्युक्ते सर्वत्र पद्भ्यां गन्तुं न शक्नुमः। अनन्तरं बस् यानं समयव्ययः भवति। पूर्वं सर्वं तस्मिन् समये लञ्च् टैम् मध्ये बस् न मिलति, तदा शिबिरगमन अवसरः कष्टं भवति। तदा एतत् सैकल् एक्स्पेडिशन् इतः पाण्डिचेरी पर्यन्तं वयं गन्तुं शक्नुमः। किमर्थं मैलापूर् पर्यन्तं गन्तुं न शक्नुमः? किमर्थं 35 किलोमीटर् ताम्बर पर्यन्तं गन्तुं न शक्नुमः? यदि शताधिक किलोमीटर् चालयितुं वयं समर्थाः चेत् विद्यमाने 20 किलोमीटर् चालयितुं न शक्नुमः वा इति मनसि एकः भावः जातः। तदा आरभ्य अधिकं इवन् यदा अध्यापिका अभवं तदापि अहं सैकल् चालनमेव कृत्वा कलाशालां प्रति गच्छामि स्म। तादृश सैकल् एक्स्पेडिशन् एकवारं कृतं। पूर्वं सर्वं गृहतः कलाशाला चेत् तदेव बहु दूरम् इति भाति। इति एकवारं पाण्डिचेरी पर्यन्तं गत्वा आगमनम् इति एका साधना जाता किल। तया साधनया यत्र कुत्रापि गच्छामः सैकल् यानेन गच्छामः। सैकल् अस्ति चेत् तत्र 50 पैसे वायुं पूरयामः चेत् पर्याप्तं। समयस्य परिपालनम्, आरोग्यस्यापि संरक्षणं, समये गच्छामः वाहनेन। अस्माकमेव वाहनं, वयं यदा चिन्तयामः तदा प्रस्थानं कुर्मः, यदा प्राप्तव्यं तदा प्राप्नुमः। तादृश समयपरिपालनं बहु उत्तमम् आसीत्। तदनन्तरं गान्धी महोदयस्य सैकल् चालनं कृत्वा एव सा गच्छति किल, तादृशम् अहं गान्धीयन् इति सर्वं भावः भवति। अतः सैकल् एक्स्पेडिशन् केवलं 5 दिनात्मक कार्यक्रमः एव नास्ति। इदानीमपि मम जीवने सैकल् चेत् कीदृश संरक्षणम्, एकं तु अस्माकम् आरोग्यम्, अन्यत् अनावश्यकतया वयं पर्यावरणस्य दूषणे अस्माकं योगदानं न कुर्मः। तद् तादृश एक चिन्तनं 5 दिनात्मक कार्यक्रमस्य इदानीमपि प्रभावः अस्ति। तदेव कलाशालायां वा विद्यालये वा वयं यत् कुर्मः, ये संयोजकाः सन्ति कदापि वृथा अस्ति किमर्थं वयं कुर्मः इति न भावयन्तु। कस्य छात्रस्य कीदृश प्रभावः कियत् कालं भविष्यति इति वयं न अवगच्छामः एव। सर्वस्य प्रभावः भवति। जी धन्यवाद महोदय। धन्यवादः। नमो नमः। नमस्कारः भगिनी। मम एकः लघु प्रश्नः अस्ति। आधुनिकी संस्कृत अनुरागिणः ये सन्ति ते किं करिष्यन्ति चेत् यत् संस्कृतस्यापि रक्षा स्यात्, संस्कृतिः अपि रक्षा स्यात्। एवं केवलं ज्ञातुमिच्छामि। इदानीम् आधुनिक संस्कृत अनुरागिणः, संस्कृत छात्राः, संस्कृत आचार्याः अथवा संस्कृत लोके ये सन्ति, केनापि सम्बन्धेन ये सन्ति, संस्कृतं स्वीकृत्य गच्छन्ति उत्तममेव। भारतीय ज्ञानपरम्परायां तेषां योगदानम् अस्ति उत्तममेव। किन्तु एक विषयः आवश्यकः, मिलित्वा कार्यकरणम्। सर्वे अपि मिलित्वा सर्वेषामपि प्रोत्साहनं कृत्वा अन्ये किं कुर्वन्ति इति जिज्ञासया तत्र मम साहाय्यं, मम ज्ञानस्य पूर्णत्वं, मम नाम आगच्छेत् इति अपेक्षां विना वयं कार्यं कर्तुं परस्परपूरकाः भूत्वा कार्यं कुर्यां तर्हि आनो भद्राः क्रतवो यान्तु विश्वतः इति ऋग्वेदस्य वाक्यमस्ति किल, तत् साक्षात् कर्तुम् अस्माभिः शक्यते। संस्कृतज्ञाः वयं तादृश एक जीवनं कर्तुं संकल्पं कुर्मः चेत् पर्याप्तं। कारणम् अस्माकं वाङ्मयं तत् प्रति नयति। अस्माकं संकल्पमात्रम् आवश्यकम् अस्ति। इदानीं जीवने अन्यान् दृष्ट्वा वयं पठनं भिन्नं, कार्यं भिन्नं, जीवनं भिन्नम् इति चिन्तयामः चेत् अन्येषाम् अस्माकं भेदः न भवति। अस्माकं ज्ञानं मात्रं न, जीवनमपि अस्ति।
ये ऋषयः सन्ति ते स्वजीवने यत् कृतवन्तः तदेव अनुभवेन दत्तवन्तः अपि। पाठनीयम् इति कृत्वा किमपि न कृतवन्तः, तेषां जीवनमेव पाठनम् अस्ति। तर्हि वयम् अस्माकं वीक्षणम् अस्माभिः परिवर्तनीयम् अस्ति। इदानीन्तनलोके सर्वे एवमेव किल सहजतया जीवन्ति, तर्हि मया किमर्थम्, अहमपि संस्कृतम् एक प्रोफेशनल रूपेण द्रष्टुं शक्नोमि किल इति न करणीयम्। तर्हि तेषां संस्कृतज्ञानां भेदः न भवेत्, भेदः एव नास्ति। संस्कृतज्ञाः एव वसुधैव कुटुम्बकम् इति चिन्तयितुं शक्नुवन्ति। संस्कृतज्ञाः सैद्धान्तिकाः भवन्ति, न तु प्राक्टिकल् इति भवन्ति इति कथयन्ति सर्वे। सम्यक् अस्ति न वा? तद् कस्य जीवनं दृष्ट्वा ते तथा कथयन्ति इति अस्ति। तेषां जीवने इदानीं मम जीवने अहं यं दृष्टवती ते एव मम आदर्शाः, किन्तु मम जीवने केचन अध्यापकान् दृष्टवती ये संस्कृतज्ञाः आदर्शपूर्वाः न सन्ति, स्वार्थजनाः आसन्, किन्तु आदर्श आचार्याणामेव प्रभावः मयि आसीत्। स्वार्थ अध्यापकानां किमपि प्रभावः न आसीत्। ते पाठितवन्तः, अहं पठितवती, किन्तु तैः लाइन बाय लाइन सिलेबस समापनमेव कर्तुं शक्यते, जीवने योगदानं कर्तुं कदापि न शक्यते। ये निस्वार्थतया आचरणेन, एतद् भगवद्गीतायां वदन्ति किल, आत्मानम् अन्यस्मिन् पश्यति, अन्य स्वस्मिन् अन्यं पश्यति इति एकं भावं वयं केवलं भगवद्गीता पाठनं कृत्वा सिलेबस् समापयित्वा न किल, अस्माभिः किञ्चित् एकांशे वा दिने कदाचित् अर्धघण्टा यावत् तादृश एक साधना पथे वयं न भवामः चेत् संस्कृतपठनेन किं प्रयोजनम्? सैन्स् मैथ्स् सर्वं यत् टेक्निकल् विषयान् पठन्ति तेषां संस्कृतज्ञानं कः भेदः? आचरणे वयं भवामः। अतः एव इदानीं ते ये उक्तवन्तः तेषां दोषः न, यान् ते दृष्टवन्तः तेषां दोषः अस्ति। अतः यावत् कति जनाः अस्मान् पश्यन्ति इति वयं न जानीमः। अन्ये पश्येयुः इति कृत्वा वयं जीवनं न कुर्मः। वयं यत् पठितवन्तः तत् भवितुं प्रयत्नं कुर्मः। इदानीं तमिळ् भाषायाम् औवयार् वदति, कर्क कसडर कट्रवै कट्रपिन् निर्क अदर्क तग। तिरुकुरल् मध्ये एकम् अस्ति किल, तिरुकुरल् अस्ति, कर्क कसडर पठतु, पठनेन संशय निवारणं भवति। कसडर कट्रवै कट्रपिन्, यद् अध्येतव्यं तस्य अध्ययन अनन्तरं तादृश जीवनं करोतु इति वदति। वयं तस्मिन् फस्ट् हाफ् मध्ये एव वयं भवामः, सेकेंड हाफ न आगच्छामः एव। अतः सर्वैः, न केवलम् आचार्यैः, यः कोऽपि पठितारः स्मः, वयं सर्वे पठामः, सर्वे अपि तस्य प्रयत्नं, वयं मनुष्याः एव किल। तद् पशूनां मनुष्याणां कः भेदः इत्युक्ते पशवः इमिटेट् कर्तुं न शक्नुवन्ति, तेषां प्रकृत्या एव भवन्ति, किन्तु वयं इवोल्व् भवामः। वयं कस्यापि एक आदर्शपुरुषस्य इमिटेट् कर्तुं शक्नुमः। मम दुःस्वभावः अस्ति चेत् आदर्शपुरुषस्य स्वभावं दृष्ट्वा मम स्वभावस्य परिवर्तनम् अहं कर्तुं शक्नोमि, किन्तु पशूनां तादृशं नास्ति। अहं यथा अस्मि तथैव अस्मि किल। अतः एव वदन्ति, साहित्य संगीत कलाविहीनः साक्षात् पशुः पुच्छविषाणहीनः, तृणं न खादन्नपि जीवमानः तद्भागधेयं परमं पशूनाम् इति भर्तृहरेः वाक्यमस्ति। तादृशं वयं केवलं संस्कृतज्ञानां विषयेण, यः कोऽपि पठितारः स्मः, पठितारः यद् पठामः, विशेषतया यत् आचरणदृष्ट्या वयं पठामः किल, जीवनं पठामः, तद् भवितुं प्रयत्नं कुर्मः। अतः एव ब्रह्मचर्यम् इति प्रथम सोपानम् अस्ति अस्माकम्।
सो ब्रह्मणि चरणीयं तत् आश्रित्य एव गृहस्थाश्रम वानप्रस्थ सन्यासं तादृश एक संस्कारः अस्ति अस्माकं। वयं ब्रह्म विषये पठामः किन्तु न चरामः इत्युक्ते तद् इन्कम्प्लीट् एव किल, पूर्णं ज्ञानं न भवति। अतः इन्स्टेड् आफ् अन्ये किं वदन्ति तद् समीचीनं न वा इति तत्र दृष्टिपातनस्य अपेक्षया वयं कथं स्याम इति अस्माकम् उपरि वयं दृष्टिं पातयामः चेत् अन्यः तथा यथा न वदेत् तादृशं वयं जीवनम् इदानीम् आरभ्य कर्तुं शक्नुमः। सम्यक् सम्यक्, धन्यवादः। धन्यवादः। महोदयाः, मम मनसि एकः प्रश्नः समुदेति। प्रश्नः अस्ति, भारतीय संस्कृते तथा संस्कृतसाहित्यं भवती व्यक्तिगतरूपेण योगदानं कृतम् इति वयं विस्तरं ज्ञातुं नयामः। तत्र वाय्स् मध्ये ग्लिचस् आसीत् इति कारणेन प्रश्नं सम्यक् न श्रोतुं शक्तवती। पुनरपि वदामि। महोदय, भारतीय संस्कृते तथा संस्कृतसाहित्यं भवती व्यक्तिगतरूपेण किं योगदानं कृतम् इति वयं विस्तरं ज्ञातुम् इच्छामः। व्यक्तिगतरूपेण चेत् इदानीं यदा संस्कृतक्षेत्रं प्रविष्टवती, पञ्चमकक्षातः संस्कृतक्षेत्रं प्रविष्टवती पठनरूपेण इति, तर्हि मम आचार्या यत्किमपि सुभाषितश्लोकं पाठितवती तत् अहं जीवने कथम् आचरितवती इत्येव प्रथमयोगदानम्। भारतीय संस्कृतेः योगदानम् अस्माकम् आचरणात् एव आगच्छति। इदानीं मम कारणेन अन्येषां कष्टं न भवेत्। अहं मम संस्कारं कथम् अहं कर्तुं शक्नोमि, तत्र बहूनि प्रयत्नेन कार्यं सुसिद्धिर्जनानां, प्रयत्नेन सद्बुद्धिवृद्धिर्जनानां, प्रयत्नेन धीरा समुद्रं तरन्ति, प्रयत्नेन वीरा गिरीन् लङ्घयन्ति, प्रयत्नो विधेयः इति पञ्चमकक्षायां पठितवती। इदानीमपि मनसि जपरूपेण चलति। यः कोऽपि इदानीम् आरब्धम् उत्तमजनाः न परित्यजन्ति इति श्लोकः अस्ति। किमपि एक उत्तमकार्यं वयम् आरम्भं कुर्मः, विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः प्रारब्धं कार्यम् उत्तमजनाः न परित्यजन्ति, अन्ये सर्वे त्यजन्ति, तर्हि अहम् उत्तमः एव इति यदा गृह्णामि तदा एकमेव मार्गः, आरब्धकार्यं न त्यजामः। कथम्? इदानीं विघ्नम् आगच्छति इत्युक्ते कुत्र विघ्नम् आगच्छति, तत्र मम वीक्षणं कथम् अस्ति, कस्य उपरि अहं ब्लेम् ददामि इति न, अत्र मम कुत्रापि मम वीक्षणे दोषः अस्ति। मम वीक्षणम् अहम् अनुसरामि चेत्, वीक्षणं परिवर्तयामः चेत् तद् वयम् अस्माकम् एक ओपनिङ्ग् आगच्छति, कुत्र अहं सम्यक् न अवगतवती, कुत्र मम दोषः अभवत् इति स्वात्मदर्शनं वयं कुर्मः चेत्, स्वात्मदर्शनमेव भारतीय संस्कृतिः। अन्यस्य विवर न क्रिटिसिजम् न, अस्माकमेव संस्करणम् एतद्। इदानीं दाक्षिण्यं स्वजने, दया परिजने, शाठ्यं सदा दुर्जने, प्रीतिः साधुजने, नयो नृपजने, विद्वज्जने प्यार्जवं, शौर्यं शत्रुजने, क्षमा गुरुजने, नारीजने धृष्टता, ये चैवं पुरुषा कलासु कुशलाः, तेष्वेव लोकस्थितिः। एकस्य पुरुषस्य लोके स्थितिः भवितव्यं चेत् केन सह कथं भवितव्यं, जीवनं पाठितवन्तः। तद् मम अस्ति वा न वा, यदि अस्ति तस्य अनुवर्तनं वर्धनं कथं करोमि, यदि नास्ति तस्य आनयनं कथं करोमि इति वयं यदा चिन्तयामः तदेव भारतीय संस्कृतेः योगदानम्। इदानीं पञ्चमकक्षातः इदानीम् आचार्यरूपेण इदानीम् एकत्र कार्यं कुर्वती अस्मि। संस्कृत श्लोकानाम् एकैक स्वांशीकृत्य जीवने तत् व्यवहाररूपेण परिवर्त्य
तत्र संस्कारम् आनीय जीवनं यदा कुर्मः सा एव प्रेरणा भवति छात्राणाम्। अहमपि मम अध्यापकानां सकाशात् तेषां जीवनेन एव प्रेरणां प्राप्तवती, तेषां पाठनेन न। यदा पाठितवन्तः तथा आसन्। सत्यं वदन्ति चेत् सत्यमेव वदन्ति। आचार्य देवो भव, अतिथि देवो भव, यान्यन वद्यानि कर्माणि तानि त्वयोपास्यानि नो इतराणि इति सर्वं सः यदा कण्ठस्थं वदति, तस्य गृहं यदा गच्छामि सः मातुः कथं सेवां कृतवान् दृष्टवती। सः केवलं पाठनं न कृतवान्, तस्य पत्न्याः कथं गौरवं ददाति, कथं तस्याः साहाय्यं करोति, ताम् अर्धाङ्गिन्याः रूपेण एक पूरक पतिः रूपेण कथं सः तिष्ठति, कथम् उत्तम पिता रूपेण सः वसति इति सर्वं वयं जीवने तेन सह भूत्वा पठितवती। तदा सः यत् पाठितवान् तथैव किल अस्ति इति अहं तथैव रिलेट् करोमि। इदानीं छात्राः अपि, आधुनिकछात्राः अधिकाधिकं शिक्षकैः गृहजनैः सह वसन्ति वा न वा, जीवनस्य अधिकांश समयः ते आचार्येण सह एव सन्ति। अतः आचार्यः एव मित्रं भवति इति चिन्तयतु, इतोपि अधिकसमयं ते कल्पयन्ति। आचार्य एव सहपाठिः भवति इति चिन्तयतु, इतोपि अधिकसमयं ते कल्पयन्ति। एवं यत् मम अध्यापकैः अहं स्वांशीकृतवती तदेव मम छात्रैः सह अहम् अस्मि। मम छात्राः अपि अन्यैः सह तादृशव्यवहारं ये स्वांशीकरणं कृतवन्तः ते कुर्वन्ति। एतदेव योगः। एवम् एका एव छात्रा आसन्। इदानीं मम 10 छात्राः सन्ति, अग्रिमवर्षे अन्य 10 भवन्ति। 10 छात्राः 100 छात्राणां कृते पाठयन्ति। संस्कारस्य दानं, प्रेरणा, जीवनरूपेण प्रेरणा, उक्त्वा न, आचरणेन प्रेरणा एव उत्तमसंस्कृतेः योगदानम् अस्ति। महोदय, भवती भारतीयसंस्कृतिविषये सुष्ठुः उक्तवती। वस्तुतः संस्कृतिस्तु प्राणभूतः भवति। यथा उक्तं, भारतस्य प्रतिष्ठे द्वये संस्कृतं संस्कृतिस्तथा। अस्तु, अनेकशः धन्यवादाः महोदयाः। धन्यवादाः भगिनी, उत्तमप्रश्नाः आसन्। धन्यवादाः। कार्यक्रमस्य चरणे औपचारिकरीत्या धन्यवादज्ञापनार्थम् अहम् अत्र समुपस्थितास्मि। अस्तु, सर्वप्रथमम् अद्यतनीयाः आमन्त्रिताः विदुषी वर्तते सा अस्ति डॉक्टर उमा महेश्वरी महोदयाः। एषा विविधकार्यव्यस्त समये अपि अस्माकं निवेदनम् उरीकृतवती। अतः एताभ्यः महोदयाभ्यः जानवीः परिवारपक्षतः अस्मत्पक्षतश्च धन्यवादान् प्रस्तौमि। एवमेव आभासिकपटले ये दर्शकाः सन्ति तेभ्यः जानवीः पक्षतः अस्मत्पक्षतश्च कार्तज्ञं बिभर्मि। एवमेव ये कार्यक्रमस्य आधारभूताः सन्ति तेभ्यो डॉक्टर विपिन कुमार झा महोदयेभ्यो आभारं प्रकटयामि। एवं प्रकारेण मार्गदर्शिका रूपे, संयोजक रूपे, तकनीकी सहायक रूपे तथा च परोक्षापरोक्ष रूपे ये सहायकाः सन्ति तेभ्यो समेभ्यो एकतन्त्रेण जानवी पक्षतः अस्मत्पक्षतश्च धन्यवादान् वितीर्य विरमामि विस्तरात्। धन्यवादाः। शान्तिमन्तः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः।